सर स्टार्ट कीजिए। ओके, थैंक यू। सुप्रभातं प्रिय छात्राः। इदानीं 47,300 संख्याकः विषयः यः वर्तते भारतीयदर्शनं, तत्र 18 पाठः भवति पञ्चकोशविवेकः। तस्मिन् विषये इदानीम् आलोचनं प्रवर्तते। इयं कक्षा उच्चतरमाध्यमिककक्षा भवति। उच्चतरमाध्यमिककक्षायाः कृते इदम् आलोचनं प्रवर्तते। तर्हि अद्य अस्माकम् आलोचनविषयः भवति पञ्चकोशविवेकः इति। अद्वैतवेदान्तम् अनुसृत्य पञ्चकोशानाम् आलोचनम् अस्य वर्गस्य उद्देश्यं भवति। तर्हि अस्मिन् वर्गे वयं किं ज्ञास्यामः इति कथयामि। ततः पूर्वं अस्माभिः पूर्ववर्गेषु यत् ज्ञातं तस्य संक्षेपेण उल्लेखः करणीयः वर्तते। अस्माभिः ज्ञातं यत् दर्शनानि द्विविधानि, आस्तिकानि नास्तिकानि च। तत्र आस्तिकदर्शनानि 6, तेषु आस्तिकदर्शनेषु उत्तरमीमांसादर्शनं भवति अन्यतमं। तस्य अपरं नाम वेदान्तः। प्रस्थानत्रयम् आश्रित्य वेदान्तस्य प्रपञ्चः। तत्र प्रस्थानत्रयं तावत् श्रुतिप्रस्थानं नाम उपनिषदः, स्मृतिप्रस्थानं नाम भगवद्गीता, किञ्च न्यायप्रस्थानं नाम ब्रह्मसूत्रम्। एतत् प्रस्थानत्रयम् आधाय आश्रित्य वेदान्तदर्शनस्य विस्तारः। वेदान्ते बहवः सम्प्रदायाः, तेषु एकः सम्प्रदायः भवति अद्वैतवेदान्तसम्प्रदायः, यश्च भगवच्छङ्कराचार्येण उपबृंहितः। तस्य अद्वैतवेदान्तदर्शनस्य मूलं प्रतिपाद्यमस्ति ब्रह्म सत्यं जगत् मिथ्या जीवो ब्रह्मैव नापरः इति। अद्वैतवेदान्त मते ब्रह्म निर्विशेषं निरुपाधिकं, न हि ब्रह्मणः कश्चित् उपाधिः वर्तते, न हि ब्रह्मणि कश्चित् विशेषः सम्भवति। एतादृशं ब्रह्म सत्यं नाम ज्ञानं नाम चेतनम् अनन्तं च, किञ्च इदं ब्रह्म आनन्दस्वरूपं भवति। अस्यैव ब्रह्मणः ज्ञानात् मुक्तिः भवति। कुतः? यतः जीवः ब्रह्मणः नैव भिन्नः वर्तते। जीवः ब्रह्मस्वरूपः एव। अतः जीवः अज्ञानकारणात् स्वस्वरूपं न जानाति, न अनुभवति। यदा जीवस्य अज्ञानं नश्यति तदा जीवः स्वस्वरूपं जानाति। यथा मेघः अस्ति चेत् सूर्यः न दृश्यते, परन्तु यदा मेघः अपगतः भवति तदा स्पष्टं सूर्यस्य दर्शनं भवति। एवम् अज्ञानमेघे दूरीभूते ब्रह्मसूर्यस्य प्रकाशः भवति। अस्य ब्रह्मणः सूक्ष्मत्वात् न हि अस्य ज्ञानं सामान्येन सर्वेषां सम्भवति। अतः ब्रह्मणः ज्ञानं यथा मुमुक्षूणां मोक्षम् इच्छूणां सम्भवेत्, तदर्थं शास्त्रेण विविधाः प्रक्रियाः कल्पिताः। तासु प्रक्रियासु कासाञ्चन प्रक्रियाणाम् आलोचनम् इदानीं प्रवर्तते। तासु प्रक्रियासु एका प्रक्रिया भवति पञ्चकोशप्रक्रिया।
अस्मिन् पञ्चकोश प्रक्रिया प्रसंगे अस्माकम् अद्यतनम् आलोचनं भवति। तर्हि पञ्चकोश विवेकेन किं ज्ञायते इति चेत् पञ्चकोश विवेकेन ब्रह्म ज्ञायते। पञ्चसु कोशेषु अभेदम् अनुभवन् आत्मा दुःखं भुङ्क्ते। यदा पञ्चकोशेभ्यः जीवः आत्मनः विवेकम्, आत्मनः भेदं जानाति, तदा जीवः मुच्यते। अतः अस्मिन् वर्गे वयं किं किम् आलोचयामः इति चेत् ब्रह्म प्रतिपादन प्रकाराः केचन सन्ति। तेषु एकः भवति अध्यारोपापवादन्यायः, शाखारुन्धति न्यायश्च। अनयोः उपाययोः आलोचनम् अस्माभिः विधास्यते। किञ्च अनात्मवस्तुभ्यः आत्मनः विवेकः कथं सम्पादनीयः इत्यस्मिन् विषये आलोचनं भविष्यति। ततः मोक्षस्य उपायः अपि कथञ्चित् अत्र उच्यते। यद्यपि अयं विषयः नास्ति तथापि विषये समागमिष्यति। ततः मुख्यं यदस्ति आत्मनः आवरकाणां पञ्चानां कोशानां परिचयः अत्र लप्स्यते। के ते पञ्चकोशाः? अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशः, विज्ञानमयकोशः, आनन्दमयकोशश्च। ततः कोशेन सह अथवा कोशैः सह तादात्म्यकारणात् ब्रह्मणः सोपाधिकत्वं, पञ्चकोश विवेकेन च निरुपाधिकं ब्रह्म ज्ञातव्यम्। अतः ब्रह्मणः सोपाधिकत्वं निरुपाधिकत्वं च अत्र प्रतिपादितं भवति। इदानीं द्रष्टव्यं भवति, शास्त्रेषु ब्रह्मणः प्रतिपादनमस्ति, तत्र प्रतिपादनप्रकाराश्च सन्ति। तेषां प्रकाराणां किं तावत् स्वरूपम् अस्मिन् विषये आलोचनम् अपेक्षते। तत्र आदिमः यः उपायः अस्ति सः भवति अध्यारोपापवादन्यायः। महान् प्रसिद्धः। अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्च्यते। प्रपञ्चहीनस्य निष्प्रपञ्चस्य ब्रह्मणः प्रपञ्चनम्, आलोचनं, विस्तारः अध्यारोपापवादन्यायेन सम्भवति। तर्हि कीदृशः अयं न्यायः? येन न्यायेन ब्रह्मणः प्रतिपादनं सम्भवति इति सुतरां ज्ञेयम्। निर्विशेषं निरुपाधिकं ब्रह्म नैव अनुभवितुं शक्यते, नैव प्राकृतैः अनुभवितुं शक्यते, तस्य सूक्ष्मत्वात्। अतः शास्त्रम् आदौ सविशेषं ब्रह्म प्रतिपादयति। सविशेष ब्रह्म प्रतिपादनद्वारा निर्विशेष ब्रह्म प्रतिपादयति। तेन ब्रह्मबोधः मुमुक्षूणां सुकरः भवति। यथा उदाहरणम्, आदौ अस्य नामरूपाभ्यां व्याकृतस्य पुरतः दृश्यमानस्य जगतः कर्त्री भवति ब्रह्म इति प्रतिपाद्यते। नाम दृश्यमानस्य जगतः कर्तृरूपेण आदौ ब्रह्म प्रतिपाद्यते। तेन सुतरां ब्रह्म जगत्कारणरूपेण अस्ति, जगत्कर्तृरूपेण अस्ति इति बुध्यते। जगत् दृश्यते, अतः जगत् सम्बद्धं ब्रह्म किञ्चित् ज्ञातं भवति। ततः न हि ब्रह्मणः ततः परं ज्ञायते यत् ब्रह्म जगतः उपादानकारणं निमित्तकारणं च भवति। न हि ब्रह्म व्यतिरिक्तस्य जगतः संभावना अस्ति। ततः परं ब्रह्मणः कर्तृत्वनिषेधः विधीयते। तेन च ज्ञायते इदं जगत् न हि वस्तुतः कृतं, न हि वस्तुतः उत्पन्नं, न हि वस्तुतः अस्ति। इदं जगत् ब्रह्मणि
कल्पितं भवति, यथा शुक्तौ रजतं कल्पितं भवति, यथा वा रज्ज्वां सर्पः। अतः अध्यारोपापवाद न्यायः सविशेष ब्रह्म द्वारा निर्विशेष ब्रह्म प्रतिपादने महत् गुरुत्वम् आवहति। अतः पश्यामः किमस्य स्वरूपम्। तत्र को नाम अध्यारोपः इति चेत् उच्यते वस्तुनि अवस्त्वारोपः अध्यारोपः। एकं वस्तु भवति, तस्मिन् वस्तुनि यदि तस्यैव वस्तुनः ज्ञानं भवेत् तद् यथार्थं ज्ञानं। पर तस्मिन्नेव वस्तुनि तस्य वस्तुनः ज्ञानं विना यदि अन्यस्य कस्यचित् वस्तुनः ज्ञानं भवति तर्हि तद्भवति भ्रमज्ञानम्। अन्यस्य वस्तुनः अस्मिन् वस्तुनि आरोपः एव भवति अध्यारोपः। यथा पुरतः रज्जुः अस्ति, यदि रज्ज्वां रज्ज्वाः एव ज्ञानं तर्हि तद् यथार्थं ज्ञानं। परन्तु यदि रज्ज्वां रज्जुभिन्नस्य सर्पस्य ज्ञानं भवति तर्हि तद् ज्ञानं नैव यथार्थं ज्ञानं भवति, तर्हि तद्भवति भ्रमज्ञानम्। एवं शुक्तौ रजतस्य योऽयम् आरोपः सः भवति अध्यारोपः। उदाहरणं यथा असर्पभूतायां रज्ज्वां सर्पस्य आरोपः। अपवादो नाम कः तर्हि? इदानीं रज्ज्वां सर्पस्य आरोपः जातः। इदानीम् अल्पः अन्धकारः आसीत्, अतः पुरतः पतिता रज्जुः रज्जुत्वेन नावगता, तत्र सर्पः अस्ति इति प्रतिभातम्। इदानीं रज्ज्वां सर्पस्य आरोपः जातः, सः अध्यारोपः। यदा तस्य अन्तिकं गत्वा ज्ञायते यत् इयं रज्जुः इति, तदा सर्पस्य बाधः भवति। तर्हि तदा सर्पस्य रज्जुमात्रत्वम् अवशिष्यते। एवं रज्जुविवर्तस्य सर्पस्य यथा रज्जुमात्रत्वं, तथैव वस्तुविवर्तस्य अवस्तुनः अज्ञानादेः प्रपञ्चस्य वस्तुमात्रत्वम् अपवादः। ब्रह्मणि अखिलं जगत् कल्पितम्। इदं जगत् ब्रह्मणः विवर्तभूतं भवति। यदा विवर्तभूतस्य जगतः मिथ्यात्वं ज्ञायते, अनित्यत्वं ज्ञायते, तदा ब्रह्ममात्रम् अवशिष्यते। अतः अवस्तुनः अज्ञानादेः प्रपञ्चस्य यदा ब्रह्ममात्रत्वं, यदा वस्तुमात्रत्वम् अवगम्यते तदा अपवादः भवति। तर्हि आदौ अध्यारोपः, ततः परम् अपवादः भवति। आदौ प्रपञ्चस्य ब्रह्मणि आरोपः भवति, ततः परं प्रपञ्चस्य ब्रह्मणि निषेधः भवति। अयमेव अध्यारोपापवादन्यायः। अनेन सविशेष ब्रह्म प्रतिपादनद्वारा निर्विशेष ब्रह्म प्रतिपादनं सुकरं भवति। अयं च उपायः मुमुक्षूणां ब्रह्मबोधाय प्रवर्तते शास्त्रेषु। सविशेष ब्रह्म प्रतिपादनद्वारा निर्विशेष ब्रह्म प्रतिपादनम् उपायस्य लक्ष्यम्। इदानीं शास्त्रस्य उद्देश्यं किम्? यथा ब्रह्म मुमुक्षुभिः बुद्धं स्यात्, ब्रह्म ज्ञानेन यथा मुक्तिः मुमुक्षूणां संभवेत्, तदर्थमेव शास्त्रस्य प्रयोजनीयता, तदर्थमेव शास्त्रस्य अवतारः। इदानीं सूक्ष्मं ब्रह्म नैव वाचा न मनसा प्राप्तुं शक्यः न चक्षुषा। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। एवं बहुधा वाचा मनसा अपरैश्च इन्द्रियैः इदं ब्रह्म नैव अवगन्तुं शक्यते इति प्रतिपाद्यते। एतादृशस्य सूक्ष्मस्य ब्रह्मणः ज्ञानं सहसा न सम्भवति। तत्र काचित् प्रक्रिया अपेक्षिता, तत्र किञ्चित् साधनम् अपेक्षितम्। इदानीं निर्विशेष ब्रह्मबोधाय
शाखारुन्धति न्यायेन पञ्चकोशविवरणं वर्तते। इदानीं शाखारुन्धति न्यायः नाम कः? यदा वधूवरयोः सद्यः विवाहः जातः तदा वरेण अरुन्धति नक्षत्रं दर्शनीयं भवति, परन्तु अरुन्धति नक्षत्रं बहु सूक्ष्मं भवति, सहसा आकाशे द्रष्टुं नैव शक्यते। तदा वरः किं करोति? आदौ कथयति, प्रिये पश्य सः कदम्बवृक्षः। तदा वधू पश्यति, आं कदम्बवृक्षः अस्ति। कदम्बवृक्षस्य दृश्यते सा शाखा। तदा स्त्री कथयति, आं कदम्बवृक्षस्य शाखा दृश्यते। तस्याः शाखायाः उपरि एकं जाज्वल्यमानं नक्षत्रं दृश्यते। आं दृश्यते। तस्य नक्षत्रस्य समन्तात् एकं क्षुद्रं नक्षत्रं दृश्यते। आं दृश्यते। तदेव अरुन्धति नक्षत्रम्। वधूः प्रतिवारं पृच्छति, एषा अरुन्धति वा, एषा अरुन्धति वा? तदा कथयति न। इदानीं वरः यदा कथयति, पश्य सः कदम्बवृक्षः, ततः परं शाखा, ततः परं नक्षत्रं, तदा पत्नी कथयति, किं तद् नक्षत्रम् अरुन्धति नक्षत्रं? तदा तद् अरुन्धति नक्षत्रं नास्ति। ततः सूक्ष्मं यत् नक्षत्रं पार्श्वे दृश्यते, वसिष्ठस्य पार्श्वे, तदेव अरुन्धति नक्षत्रं भवति। तन्नाम किम्? आदौ स्थूलः एकः वृक्षः, ततः परं ततोपि सूक्ष्मा वृक्षस्य शाखा, ततः परं शाखायाः अपि सूक्ष्मं वसिष्ठनक्षत्रं, ततः वसिष्ठनक्षत्रादपि सूक्ष्मम् अरुन्धति नक्षत्रम्। एषा भवति स्थूलात् सूक्ष्मतरं सूक्ष्मतमं प्रति बोधस्य प्रकारः। अयमेव शाखान्यायः। अनेनैव न्यायेन ब्रह्मणः उपदेशः शास्त्रेषु पञ्चकोशप्रतिपादनद्वारा प्रकाश्यते। अतः कोशाः यदा आलोचिताः भविष्यन्ति तदा स्थूलेभ्यः कोशेभ्यः सूक्ष्मतरं सूक्ष्मतमं कोशं प्रति शास्त्रस्य गतिः भवति। अन्ते सकलकोशनिषेधद्वारा निर्विशेषं ब्रह्म प्रतिपाद्यते। पञ्चकोशाः के इति चेत् अस्मिन् विषये आलोचनं करणीयम्। तथा हि सत्यं ज्ञानम् अनन्तं ब्रह्म जीवस्य हृदयगुहायाम् उपलब्धव्यम्। उच्यते आत्मास्य जन्तोर्निहितो गुहायां। का सा गुहा? बुद्धिगुहा भवति। ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि। उच्यते तत्र ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति। हे अर्जुन, ईश्वरः सर्वभूतानां हृद्देशे तिष्ठति, हृदयगुहायां तिष्ठति, बुद्धिगुहायां तिष्ठति। इदानीं हृदयगुहां परितः ब्रह्मस्वरूपस्य आबरकाः पञ्चकोशाः वर्तन्ते। यथा खड्गः भवति, खड्गस्य आवरणाय आबरकः कोशः अस्ति। खड्गात् कोशः एवं प्रकारेण अङ्गीक्रियते। कथम्? एवं आत्मनः अपि आबरकाः भवन्ति। एते पञ्चकोशाः। एते पञ्चकोशाः हृदयगुहां परितः अवस्थिताः वर्तन्ते। कोशवत् आच्छादकत्वात् एते कोशा इत्युच्यन्ते। यतः एतैः कोशैः आत्मा आवृतः भवति, जीवात्मा समावृतः तिष्ठति। अतः जीवः स्वस्वरूपं नैव अवगच्छति।
जीवः नैव जानाति सः नित्य शुद्ध बुद्ध मुक्त स्वभावः अस्ति, सः अनन्तः अस्ति, सः आनंद स्वरूपः अस्ति इति न जानाति पंचकोश आवरण कारणात्। तस्मादेव एते कोशा यथा अथवा यथा कोशं निर्माति ततः अन्तः म्रियते, तथैव एते कोशाः अपि जीवस्य कृते दुःखदाः भवन्ति। एते पञ्चकोशाः के उच्यते? अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशः, विज्ञानमयकोशः, आनन्दमयकोशश्च। कथं ज्ञायते एते कोशाः सन्ति इति? श्रुतयः अत्र प्रमाणं। तथा हि तैत्तिरीय उपनिषदि वर्तते, तस्माद् वा एतस्माद् अन्नमयात् अन्योन्तर आत्मा प्राणमयः, तस्माद् वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः, तस्माद् वा एतस्माद् मनोमयात् अन्योन्तर आत्मा विज्ञानमयः, तस्माद् वा एतस्माद् विज्ञानमयात् अन्योन्तर आत्मा आनंदमयः। उच्यते पंचदश्यां पुनः विद्यारण्य स्वामिना, अन्नं प्राणो मनो बुद्धिरानन्दश्चेति पंचते कोशास्तैरावृत स्वात्मा विस्मृत्या संश्रुतिं व्रजेत् इति। तर्हि अन्नं नाम अन्नमय कोशः, अन्नविकारः भवति, प्राणमय कोशः मनः नाम मनोमय कोशः, बुद्धिः नाम विज्ञानमय कोशः, अन्ते च आनंदमय कोशः। एते पंचकोशाः भवन्ति। इदानीम् एतेषां पंचकोशानां किं तावत् सामान्यं स्वरूपं, कथं लघुना उपायेन पंचकोशानां स्वरूपं ज्ञातुं शक्यते इति चेत् उच्यते, तत्र विश्वस्य, विश्वः नामकः पूर्ववर्गेषु आलोचितः वर्तते, व्यष्टि स्थूल शरीर अभिमानी चैतन्यं भवति विश्वः। इदानीं विश्वस्य यद् व्यष्टि स्थूल शरीरं तन्नाम भवतां यत् शरीरं, मम यत् शरीरं, तत् शरीरं भवति अन्नमय कोशः। कुतः शरीरस्य एवं विधं नाम? यतः शरीरम् अन्नेन वर्धते। यदि अन्नं न भुज्यते तर्हि शरीरमपि नश्यति। जन्मनः मातृदेहात् बहिरागमनात् पूर्वं मातृभुक्तेन अन्नेन देहस्य वर्धनं भवति। ततः परं बहिः यदा आगच्छति शिशुः तदा बाह्येन स्वभुक्तेन अन्नेन देहस्य परिचर्या, देहस्य उपचयः भवति। अतः अन्नस्य विकारः भवति अयं देहः, अन्नस्य विकारभूतं भवति इदं शरीरं, तस्मादस्य नाम भवति, अन्वर्थं नाम भवति अन्नमयकोशः इति। कोशः प्राणः, व्यानः, उदानः, समानः इति पंच प्राणाः, किंच वाक् पाणिः पादः पायुः उपस्थः इति पंचकर्मेन्द्रियाणि मिलित्वा भवति प्राणमय कोशः। मनः ज्ञानेन्द्रियैः सहितं मनोमय कोशः भवति। ज्ञानेन्द्रियाणि कानि? श्रोत्रं, त्वक्, अक्षि, जिह्वा, घ्राणं च। तर्हि एतैः पंच ज्ञानेन्द्रियैः सहितं मनः भवति मनोमय कोशः। को नाम विज्ञानमय कोशः? ज्ञानेन्द्रियैः सहिता बुद्धिरेव विज्ञानमय कोशः भवति। कः आनंदमय कोशः? प्रियमोद प्रमोदादि वृत्ति सहिता अविद्या एव आनंदमय कोशः। एतेषु अन्नमय कोशस्तावत् स्थूल शरीरं, प्राणमय मनोमय विज्ञानमय कोशाः साकल्येन सूक्ष्म शरीरं भवति, आनंदमय कोशश्च कारण शरीरं भवति। एवं पंचकोशानां सामान्य परिचयः दातुं शक्यते। आदौ
अन्नमय इदानीं अन्नमयकोशस्य शाखारुन्धति न्यायः किल आश्रीयते, अतः सर्वेभ्यः स्थूलः भवति यः कोशः तस्मादेव कोशात् आलोचनं प्रारभते। ततः स्थूलात् सूक्ष्मतरं सूक्ष्मतमं कोशं प्रतिपाद्य अन्ते कोश विवेकेन आत्मा निर्विशेषः निरुपाधिकः प्रतिपादयिष्यते। तर्हि आदौ ज्ञातव्यं को नाम अन्नमयकोशः। सामान्यतः ज्ञातं, विशेषेण इदानीम् उच्यते। पंचीकृतेभ्यः भूतेभ्यः समुत्पन्नः स्थूलदेह एव अन्नमयकोशः भवति। अस्माभिः ज्ञायते सूक्ष्माणि भूतानि भवन्ति, तेभ्यः सूक्ष्मेभ्यः भूतेभ्यः पंचीकरणद्वारा स्थूलभूतानि उत्पद्यन्ते। तेभ्यः स्थूलेभ्यः भूतेभ्यः समुत्पन्नः यः स्थूलदेहः सः भवति अन्नमयकोशः। स्थूलः देहः अन्नस्य विकारः भवति। अन्नविकारत्वात् अयं कोशः अन्नमयकोश इत्युच्यते। इदानीम् अन्नमयकोशे स्थूलशरीरे जीवस्य अभिमानः भवति। अभिमानः नाम तादात्म्यबोधः। यथा यदा पुत्रः जातः तदा पुरुषः आत्मनि पितृत्वाभिमानं कुरुते। अहं पिता इति अभिमानः तस्य भवति। यः पाठयति महाविद्यालयेषु विश्वविद्यालयेषु विद्यालयेषु तस्य अभिमानः भवति अहं शिक्षकः इति। एवं जीवस्य अभिमानः भवति अहम् इदं स्थूलशरीरमिति। यद्यपि आत्मा भिन्नः स्थूलशरीरं च भिन्नं, तथापि अज्ञानवशात् जीवः तं विवेकं तं भेदं न जानाति। जीवः विविक्तेपि स्थूलशरीरे, जीवः स्वात्मनः भिन्नेपि स्थूलशरीरे आत्माभिमानं कुरुते। तस्य उदाहरणं सर्वत्रैव सुलभं। वयं किं कथयामः? अहं स्थूलः। वस्तुगत्य आत्मा सूक्ष्मः भवति, आत्मनः स्थूलत्वं न सम्भवति। स्थूलः भवति देहः, देहस्य एव स्थूलत्वं। परन्तु जीवः किं जानाति? जीवः किं कथयति? अहं स्थूलः इति। तन्नाम शरीरेण सह, स्थूलशरीरेण सह जीवः तादात्म्यम् अनुभवति, अतः व्यवहरति। अहं स्थूलः, अहं कृशः। शरीरवर्णम् अधिकृत्य कथयति अहं गौरः, अहं श्यामः इति महान् भ्रमः। अयं च स्थूलः भ्रमः भवति। एवं अन्नमयकोशे यदा जीवस्य अभिमानः भवति तदा जीवः अन्नमयकोशात्मा भवति, अन्नमयकोशस्वरूपः भवति। ततः अन्नमयकोशात् सूक्ष्मतरः भवति प्राणमयकोशः। यतः इदं शरीरं स्थूलं स्पर्ष्टुं शक्यते, बाह्यवस्तु सूक्ष्म ततोपि सूक्ष्म, किञ्च कर्मेन्द्रियाणि ततोपि सूक्ष्मतराणि। अतः प्राणमयकोशः अन्नमयकोशात् सूक्ष्मं भवति। तत्र प्राणमयकोशः नाम पञ्चप्राणाः किञ्च कर्मेन्द्रियाणि। तत्र आदौ उच्यते के तावत् पञ्चप्राणाः? प्राणः, अपानः, व्यानः, उदानः, समानश्चेति। देहस्य विविधेषु स्थानेषु एते वायवः तिष्ठन्ति। प्राणस्तु एकः एव, तस्य विविधकार्यवशात् किञ्च स्थानभेदवशात् विविधं नाम। तथा हि उच्यते हृदये विद्यमानः वायुः भवति प्राणः, पायुदेशे विद्यमानः वायुः भवति अपानः, नाभौ स्थितः वायुः समानः, कंठे विद्यमानः वायुः भवति उदानः, व्यानः तु सर्वशरीरगामी भवति।
एवं पंच इंद्रियाणि कर्मेन्द्रियाणि अपि सन्ति। कर्म साधकानि इंद्रियाणि भवन्ति कर्मेन्द्रियाणि। कानि तानि? वाक्, तस्य कार्यं कथनं, पाणिः, तस्य कार्यम् आदानं, पादः, तस्य कार्यं चलनं, पायुः, तस्य कार्यं विसर्जनम्, उपस्थः, तस्य कार्यम् आनन्दः। एवं पंच कर्मेन्द्रियाणि। एवं प्राणादि पंचकं कर्मेन्द्रियैः सहितं प्राणमय कोशः भवति। तर्हि अन्नमय कोशः अत्यन्तं स्थूलः, अन्यो ततः सूक्ष्मतरः कोशः भवति प्राणमय कोशः। प्राणमय कोशादपि सूक्ष्मतरः भवति मनोमय कोशः। किं नाम मनः इति चेदुच्यते संकल्प विकल्पात्मकम् अंतःकरणं भवति मनः। संकल्प मनः एव संकल्पं विकल्पं करोति। अंतःकरणम् एकमेव। कार्यभेदात् अंतःकरणस्य विविधं नाम भवति। यथा एकः एव मनुष्यः यदा सः पाठयति तदा सः शिक्षकः भवति, यदा सः रन्धनं करोति पाकं करोति तदा पाचकः भवति, यदा क्रीडति तदा क्रीडकः भवति, यदा गायति तदा गायकः भवति। एवमेव अंतःकरणम् एकमेव वर्तते। यदा यादृशं कर्म करोति तदनुसारेण तस्य तादृशं नाम भवति। यदा अंतःकरणं संकल्पं विकल्पं च करोति तदा तदेव मनः इति उच्यते। यदा अंतःकरणं निश्चयं करोति निश्चिनोति तदा अंतःकरणं बुद्धि इति उच्यते। यदा सः स्मरणं करोति तदा चित्तमिति उच्यते। यदा गर्वं करोति तदा अहंकारः इति उच्यते। एवं संकल्प विकल्पात्मकम् अंतःकरणं भवति मनः। इदं मनः ज्ञानेन्द्रियैः सहितं मनोमय कोशः भवति। तत्र ज्ञानेन्द्रियाणि कानि? ज्ञानसाधकानि पंच इन्द्रियाणि भवन्ति। ज्ञानेन्द्रियाणि कानि तानि? श्रोत्रं, त्वक्, अक्षि, जिह्वा, घ्राणं च। एतानि रूपं, स्पर्शः, एतानि शब्दं, स्पर्शं, रूपं, रसं, गन्धं च गृह्णन्ति यथाक्रमम्। एवं पंच ज्ञानेन्द्रियैः सहितं मनः मनोमय कोशः भवति। वस्तुगत्या कथम् इन्द्रियमय कोशः इति नाम अस्य न जातम्, अथवा ज्ञानेन्द्रिय कोशः किमर्थं मनसः एव नाम गृहीतम् इति प्रश्नः सुतराम् उदेति मनस्सु। उच्यते वस्तुगत्या इन्द्रियाणि न हि स्वतः, इन्द्रियाणां स्वतः प्रवृत्तिः नास्ति। मनसा अधिष्ठितानि एव इन्द्रियाणि प्रवर्तन्ते। यदि मनसा सह इन्द्रियस्य संयोगः न स्यात् तर्हि ततः ज्ञानं न संभवति। कदाचित् अस्माकं भवति किल, वयं पश्यामः तथापि कस्यचिदपि वस्तुनः ज्ञानं न भवति। श्रुतिः अपि कथयति यत् अन्यत्र मना अभूवं नाश्रौषं, मम मनः अन्यत्र आसीत् ततः अहं श्रोतुम् असमर्था। इदानीं भवतां पार्श्वे अपि बहवः शब्दाः भवन्ति, परन्तु भवन्तः मम एव शब्दम् इदानीं शृण्वन्ति। अतः बाह्यविषयेषु इन्द्रियसंयोगः नास्ति। किञ्च इदानीं मनसा सह इन्द्रियस्य संयोगः अस्ति, अतः श्रोतुं शक्यते। कदाचित् नाम बहिः शब्दः अस्ति तथापि वयं न शृणुमः। कदाचित् कश्चित् आह्वयति, परन्तु वयं यदि एकाग्रं तिष्ठामः तत् श्रोतुं न अर्हाः वयं। तन्नाम तदा मनसा सह इन्द्रियस्य सम्बन्धः नास्ति। अतः इन्द्रियाणि मनसा अधिष्ठितानि, मनसा प्रवर्तितानि भवन्ति। अतः मनसः एव प्रामुख्यात् अस्य कोशस्य नाम भवति मनोमय कोशः इति। इदानीं मनः बहु गुरुत्वपूर्णं भवति। उच्यते
मन एव मनुष्याणां कारणं बन्धमोक्षयोः। मनः एव मनुष्याणां बन्धनस्य मोक्षस्य च कारणं भवति। कथमिति चेत् अयं दृश्यमानः यः प्रपञ्चः सः प्रपञ्चः मनसा एव गृह्यते। मनः नास्ति तर्हि प्रपञ्चस्य ग्रहणं न सम्भवति। यथा जाग्रत्काले मनः अस्ति, अतः स्थूलविषयाणां ग्रहणं भवति। स्वप्नावस्थायां मनः अस्ति, बाह्येन्द्रियाणि न सन्तु, नाम मनः अस्ति, अतः सूक्ष्मविषयाणां ग्रहणं भवति। सुषुप्तौ तु मनः नास्ति, अतः सुषुप्तौ जगतः प्रतीतिः अपि नास्ति। अतः यावत् कालपर्यन्तं मनः अस्ति तावत् कालपर्यन्तं जीवस्य संसारः। यदा मनः न स्थास्यति तदा संसारः अपि न स्थास्यति। उच्यते मनसो ह्यमनी भावे द्वैतं नैवोपलभ्यते। यदा मनसः अमनी भावः भवति तदा द्वैतस्य उपलब्धिः नैव सम्भवति। अतः यावत् मनः अस्ति तावत् कालपर्यन्तं जीवस्य संसारः। यदा मनः नास्ति तदा जीवस्य संसारः नास्ति। अतः किं तावत् शुद्धं मनः, किं तावत् अशुद्धं मनः? यत् मनः संसारं प्रति नयति तत् मनः भवति अशुद्धं मनः। राग द्वेष मोहादि विशिष्टं मनः भवति अशुद्धं मनः। यदा च मनः शुद्धं भवति कर्मणा विवेकेन वैराग्येन, यदा मनसः शुद्धता जायते, यदा च श्रुत्युपदेशम् अंगीकृत्य गुरूणाम् उपदेशम् अंगीकृत्य तदनुसारं चलित्वा यदा मनः शुद्धं भवति तदा तदेव शुद्धं मनः आत्मनः बोधे कारणं भवति। किमुच्यते? मनसैवानुद्रष्टव्यं नेह नानास्ति किंचन। तर्हि मनसा एव सर्वं द्रष्टव्यं भवति, मनसा एव ब्रह्मणः बोधः सम्भवति। अतः उच्यते मन एव मनुष्याणां कारणं बन्धमोक्षयोः। मनः एव मनुष्याणां बन्धनस्य मोक्षस्य च कारणं भवति। तर्हि मनोमयकोशात् ततः आगच्छति विज्ञानमयकोशः। मनोमयकोशात् सूक्ष्मतरः कोशः भवति विज्ञानमयकोशः। तर्हि विज्ञानमयकोशः मनोमयादपि सूक्ष्मः भवति। विज्ञानमयकोशे किं किम् अस्ति, किं किं स्वीकृत्य विज्ञानमयकोशः भवति? उच्यते निश्चयात्मकम् अंतःकरणं भवति बुद्धिः, बुद्धिः ज्ञानेन्द्रियैः सहिता विज्ञानमयकोशः भवति। अस्माभिः पूर्वोक्तम् अंतःकरणम् एकमेव, तस्य विविधं कार्यं, तत् कार्याधारेण तस्य नाम भवति। यदा अंतःकरणं निश्चिनोति इदम् एतत् इति, तदा एव तस्य बुद्धिः इति नाम। बुद्धिः श्रोत्रत्वग् अक्षिजिह्वा घ्राणम् इति पञ्च ज्ञानेन्द्रियैः सहिता विज्ञानमयकोशः भवति। इदानीं मनो हि करणं बुद्धिश्च कर्ता भवति। अतः अहंकर्ता इति यः कर्तृत्व अभिमानः, सः अभिमानः बुद्धेः कार्यं भवति। लौकिकेषु वैदिकेषु च कर्मसु विज्ञानमयकोशः एव कर्ता भवति। विज्ञानमयकोशः एव कर्ता। इदानीं यदि
सम्यक् रूपेण चिन्त्यते तर्हि पश्यामः वयं यत् बुद्धिः परमात्मनः सन्निकृष्टः वर्तते। बुद्धिः उपाधिः भवति, सः परमात्मनः सन्निकृष्टः वर्तते। यतः परमात्मनः सन्निकृष्टः भवति बुद्धिः, अतः बुद्धौ परमात्मनः प्रतिबिम्बं भवति। बुद्धौ योऽयं परमात्मनः प्रतिबिम्बं सः एव जीवः इत्युच्यते। यथा पुरतः यदि एकं दर्पणमस्ति, तत्र यदि मुखस्य प्रतिबिम्बं पतति, तर्हि तस्मिन् दर्पणे विद्यमानं यत् मालिन्यं तत् मालिन्यं मुखे अस्ति इति भाति। तथैव उपाधिः भवति बुद्धिः। बुद्धौ विद्यमानं यत् कर्तृत्वं भोक्तृत्वं तत् परमात्मनः इति प्रतिभाति। अतः एव प्रतिबिम्बभूतः जीवः चिन्तयति यत् अहं कर्ता, अहं भोक्ता। तस्मादेव जीवस्य कर्मचक्रे आवृत्तिः कर्तृत्व भोक्तृत्व बोधकारणात्। तस्मादेव जीवस्य बन्धः मनोमयकोशात् सूक्ष्मतरकोशः भवति। अयं विज्ञानमयकोशः। किञ्च विज्ञानमयकोशे बुद्धिरेव मुख्या भवति। विज्ञानं नाम तत्र बुद्धिः इति। यदा बुद्धिरूपं दर्पणं नास्ति तदा जीवोऽपि नास्ति। इदानीं यथा चिन्तयन्तु, एकः स्फटिकः अस्ति। स्फटिकः स्वच्छः भवति। यदा स्फटिकस्य समीपे एकं रक्तवर्णं जपापुष्पं स्थाप्यते तदा किम् अनुभूयते? स्फटिकमेव रक्तवर्णमिति। तदा रक्तः स्फटिकः इति व्यवहारः भवति। परन्तु वस्तुगत्या स्फटिकः रक्तवर्णः नास्ति, स्फटिकः स्वच्छः भवति। जपापुष्पस्य यः रक्तवर्णः सः एव तत्र प्रतिबिम्बते। एवमेव बुद्धौ चैतन्यस्य प्रतिबिम्बनं भवति। परन्तु बुद्धिगताः ये दोषाः ते आत्मनि आरोपिताः भवन्ति। एवं अतः उच्यते यत् बुद्धिः जीवम् अनुगच्छति। जीवः अस्ति चेत् अवश्यम् एव तत्र उपाधिरूपेण बुद्धिः अस्ति। बुद्धिरूपदर्पणाभावे जीवोऽपि नास्ति। यदा बुद्धिरूपं दर्पणं नास्ति तदा जीवोऽपि न भवति। अतः यावत् कालपर्यन्तं बुद्धेः स्थितिः तावत् कालपर्यन्तं जीवस्य स्थितिः भवति। अन्तिमः कोशः नाम बुद्धेः अपि सूक्ष्मतरः कोशः यः सर्वेषां स्थूल सूक्ष्म प्रपञ्चानां कारणं भवति, सः भवति आनन्दमयकोशः अविद्या। अस्य आनन्दमयकोशस्य भानं कदा भवति? कदा अस्य आनन्दमयकोशस्य अनुभवः भवति इति चेत् उच्यते सुषुप्त्यवस्थायाम् अस्य कारणशरीरस्य भानं भवति। अविद्यात्मकं हि कारणशरीरं नाम अविद्या एव कारणशरीरं भवति। कीदृशी अविद्या उच्यते? मलिनसत्त्वविशिष्ट अविद्या हि आनन्दमयकोशः। इदानीं सत्त्वस्य मालिन्यं नाम किं? वयं जानीमहे यत् अज्ञानं गुणत्रयविशिष्टं भवति, त्रिगुणात्मकं भवति। तस्य अज्ञानस्य सर्वाणि अपि कार्याणि त्रिगुणात्मकानि भवन्ति। इदानीम् अज्ञाने अविद्यायां वा सत्त्वं रजः तमः इति त्रयः गुणाः वर्तन्ते। यदा अविद्यायां सत्त्वगुणस्य प्राधान्यम् अस्ति, परन्तु तथापि रजोगुणस्य किञ्चित् आधिक्यं वर्तते, तमोगुणस्य किञ्चित् आधिक्यं वर्तते। सत्त्वापेक्षया आधिक्यं नास्ति, परन्तु आधिक्यं वर्तते। ज्ञातं? तदा एव मलिनसत्त्वविशिष्टा भवति अविद्या। यदा च रजः तमः बहु न्यूनं वर्तते, तदा
उच्यते यत् शुद्ध सत्व विशिष्टा एवं मलिन सत्व विशिष्टा अविद्या ही आनंदमय कोशः भवति। नाम यत्र सत्वं वर्तते परन्तु रजः तमश्च अधिकतया वर्तते तादृशं यदज्ञानं तादृशी या अविद्या सा भवति आनंदमय कोशः। इदानीं तस्य मलिनसत्त्वस्य त्रयः वृत्तयः भवन्ति प्रियः मोदः प्रमोदश्च। एतेषां कः भेदः उच्यते इष्टवस्तु दर्शनजन्यं सुखं भवति प्रियः। यदा एकं प्रियम् एकं इष्टं वस्तु इदानीं चिन्तयन्तु मम इष्टम् इदानीं किञ्चित् भोजनं रसगोलकं मम इष्टं वर्तते तर्हि तद् दर्शनेन मम यत् सुखं जायते तत् सुखं भवति प्रियः। ततः हस्ते आदाय तस्य लाभानन्तरं यत् सुखं जायते सः तत् सुखं भवति मोदः। ततः परं रसगोलकस्य भोजनं क्रियते भोजनेन यत् सुखं जायते तत् सुखं भवति प्रमोदः। एवं प्रियमोद प्रमोदादि वृत्ति सहितम् अज्ञानं भवति आनन्दमय कोशः। यतः एताः वृत्तयः वर्तन्ते स्वरूपतः वर्तन्ते अतः सुषुप्तौ आनन्दः अनुभूयते अज्ञानमपि अनुभूयते। एत सूक्ष्माः वृत्तयः सन्ति साक्षिणा साक्षात् क्रियते अतः तदा आनन्दः अनुभूयते किञ्च तदा अज्ञानमपि अनुभूयते। कुतः एतत् ज्ञायते न हि तदा मनः अस्ति यत् सः साक्षात् कथयेत् यत् अहम् आनन्दितः अस्मि अथवा अहं किञ्चित् न जानामि इति। आम् तदा सुषुप्तौ इदं ज्ञानं न भवति सुषुप्तौ एवं न उच्यते परन्तु एवं ज्ञानं भवति। तत् कुतः ज्ञायते यतः सुषुप्तेः उत्थाय जीवः किं कथयति सुखम् अहम् अस्वाप्सं न किञ्चिदवेदि सम्। अहं बहु आनन्देन सुप्तः आसं किञ्चिदपि न ज्ञातवान्। अहं बहु आनन्देन सुप्तः आसं अहं न किञ्चित् ज्ञातवान् इति स्मृतिः। स्मृतिः अस्ति नाम अवश्यम् एव संस्कारः तिष्ठेत्। संस्कारं विना स्मृतिः न भवति। संस्कारः अनुभवजन्यः भवति। यदि अनुभवः न स्यात् तर्हि संस्कारः न उत्पद्येत। अतः आदौ अनुभवः जातः अनुभवात् संस्कारः जातः संस्काराच्च स्मृतिः जाता। अतः सुप्तोत्थितस्य यतः भवति अनुभवः अहं सुखेन निद्रितवान् अहं किञ्चित् न ज्ञातवान् एतेनैव ज्ञायते। अवश्यमेव सुषुप्तौ तस्य अनुभवः जातः नो चेत् संस्कारद्वारा इदानीं स्मृतिः नैव सम्भवति। अतः एवं भवति आनन्दमयकोशः। परन्तु इदं ज्ञेयं यत् एतदखिलं नाम अन्नमयकोशः प्राणमयकोशः मनोमयकोशः विज्ञानमयकोशः आनन्दमयकोशः एते सर्वे आत्मनः आवरणभूताः आत्मनः बन्धनस्य कारणानि भवन्ति। तस्मादेव एतेषां कोशत्वम् एतेषाम् आवरकत्वात् यतः एते आत्मस्वरूपम् आवृण्वन्ति। इदानीम् एतैः कोशैः तादात्म्यकारणात् एतैः कोशैः ऐक्यबुद्धिकारणात् आत्मनः दुःखमिति पूर्वमुक्तम्। उच्यते विद्यारण्यस्वामिना पञ्चदश्यां तत्तत् कोशैस्तु तादात्म्याद् आत्मा तत्तन्मयो भवेत्। तत्तत् कोशैस्तु तादात्म्यात् नाम येन येन कोशेन आत्मा अभेदम् अनुभवति यस्मिन् यस्मिन् कोशे आत्मनः तादात्म्य अभिमानः भवति आत्मा तत्तन्मयः भवति। यदा शरीरे आत्मनः अभिमानं भवति तदा अन्नमयकोशः भवति। यदा प्राणमयकोशे अभिमानः तदा आत्मा तन्मयः भवति। यदा मनोमय विज्ञानमय आनंदमय कोशे आत्मनः अभिमानः तदा आत्मा तत्तन्मयः भवति। तेन सह अभिन्नः भवति। आत्मा स्वम् अन्नमयं प्राणमयं मनोमयं विज्ञानमयं मनुते।
एवं वस्तुगत्या यद्यपि पंचकोशाः आत्मनः अत्यन्तं भिन्नाः, एते पंचकोशाः जडभूताः भवन्ति, आत्मा चेतनः अस्ति। एते पंचकोशाः अनित्याः वर्तन्ते, आत्मा नित्यः भवति। यद्यपि बुद्धिः किंच अज्ञानम् एतेषाम् अनादित्वम् उच्यते, तथापि अज्ञानस्य अनादित्वम् उच्यते, परन्तु अनादित्वेपि एतेषाम् अनन्तत्वं नास्ति। ज्ञानोदये सति एतेषां क्षयः भवति। अतः कथञ्चिदपि एतेषां नित्यत्वं नास्ति। आत्मा नित्यः, पंचकोशाः न नित्याः। तर्हि पंचकोशाः अत्यन्तं भिन्नाः, तथापि भ्रमवशात् जीवः आत्मानं पंचकोशैः अभिन्नं मनुते। तस्मादेव तस्य संसारः, तस्मादेव तस्य अखिलं कष्टं, तस्मादेव तस्य जनन मरण चक्रे आवृत्तिः भवति। तर्हि कथम् अन्नमयादिकोशेभ्यः आत्मा भिन्नः इति बोद्धुं शक्यते? काः तत्र युक्तयः? इदानीम् आदौ यत् न दृश्यते तत् युक्त्या स्थाप्यते, ततः परं तस्य निदिध्यासनेन तत् हृदयङ्गमं भवति। तर्हि अन्नमयादिकोशाः न आत्मा इति अस्माभिरुक्तं, परन्तु युक्त्या तदिदानीं प्रतिपाद्यते, अन्नमयादीनाम् आत्मत्वनिरासः। तथा हि स्थूलशरीरं भवति अन्नमयकोशः। इदानीं स्थूलशरीरं भवति जडम्, अतः मरणादनन्तरं यदा जीवः शरीरं त्यक्त्वा गच्छति तदा जडमेव शरीरं पतितं तिष्ठति, स्थूलशरीरं भवति जडं। किञ्च अस्य शरीरस्य उपचयः अपचयश्च अस्ति, अस्य वृद्धिः भवति, अस्य क्षयः भवति। तर्हि इदं स्थूलशरीरं जडं क्षीयमाणं च, किञ्च शरीरे क्रिया अपि अस्ति, गच्छति आगच्छति। एतेनैव ज्ञायते यत् इदं शरीरम् आत्मा भवितुं नार्हति, यतः श्रुतिषु आत्मा नित्यत्वेन प्रतिपाद्यते। नित्यो नित्यानां चेतनश्चेतनानां सत्यं ज्ञानमनन्तं ब्रह्म, आत्मनः नित्यत्वम् असकृदुच्यते। किञ्च आत्मा जडः नास्ति, चेतनः अस्ति। आत्मा सविकारः नास्ति, आत्मा निर्विकारः अस्ति। किञ्च आत्मा निष्क्रियः अस्ति, आत्मनि न क्रियाः सम्भवन्ति। अतः आत्मा कथञ्चिदपि अन्नमयकोशः भवितुं नार्हति। इदानीं यः जीवः शरीरे तादात्म्यबुद्धिं करोति, ततः अहं स्थूलः अहं कृशः इति कथयति, सः मूढः भवति। यश्च शरीरातिरिक्तं शुद्धं निर्विशेषम् आत्मानं जानाति, स हि अमूढः, सः पंडितः भवति। अतः स्थूलशरीरं न आत्मा इति प्रायः सामान्यतः बहवः एव अवगच्छन्ति। कदाचित् अस्मादृशाः प्राकृताः अपि युक्त्या स्थापयितुं शक्नुयुः यत् इदं शरीरं न आत्मा इति, परन्तु ततोपि सूक्ष्मतराः कोशाः ये वर्तन्ते तत्र भेदः कदाचित् कर्तुं नैव शक्यते। तथैव यथा स्थूलशरीरं न आत्मा, प्राणाः अपि किञ्च इन्द्रियाणि अपि आत्मा न सन्ति। यथा प्राणाः जडाः भवन्ति, इन्द्रियाणि अपि जडानि भवन्ति, प्राणाः क्रियावन्तः भवन्ति, किञ्च परिच्छिन्नाः विशिष्टविशिष्टस्थानेषु एव लभ्यन्ते। एवं इन्द्रियाणि अपि क्रियावन्तः परिच्छिन्नाः भवन्ति। अतः प्राणाः इन्द्रियाणि प्राणैः इन्द्रियैश्च मिलित्वा यः कोशः, सः कोशः अपि आत्मा भवितुं नार्हति। ज्ञातम्? अतः आत्मा एतेभ्यः प्राणेभ्यः इन्द्रियेभ्यश्च भिन्नः भवति। अतः प्राणमयकोशः न आत्मा। एवं मनोमयकोशः अपि आत्मा भवितुं नार्हति। कथं मनोमयकोशः आत्मा भवितुं नार्हति? यतः मनः करणं भवति, मनोद्वारा किञ्चित् कार्यं साध्यते, आत्मा करणं न भवति। न तस्य कार्यं करणं च विद्यते, न तत् समश्चाभ्यधिकश्च दृश्यते। एवं
किंच मनसः वृत्तयः मनसः विकाराः सन्ति कामः क्रोधः ह्रीः धीः भीः एतद् अखिलं मनसः विकाराः भवन्ति इदानीम् आत्मा निर्विकारः भवति आत्मा विकारी नास्ति अतः मनसः आत्मनः पार्थक्यं सुतरामस्ति मनः भिन्नम् आत्मा भिन्नः ततः विज्ञानमयकोशः यः भवति सः विज्ञानमयकोशः अपि आत्मा भवितुं नार्हति कुतः इदानीं विज्ञानमयकोशः सर्वदा वर्तते इति न जाग्रत अवस्थायां स्वप्नावस्थायां विज्ञानमयकोशः अस्ति परन्तु सुषुप्ति अवस्थायां विज्ञानमयकोशः न तिष्ठति तस्य लयः भवति अतः विज्ञानमयकोशः नित्यः नास्ति विज्ञानमयकोशः चिरन्तनः नास्ति परन्तु आत्मा नित्यः अस्ति अतः किञ्च विज्ञानमयकोशः जडः भवति आत्मा चेतनः भवति एवं विज्ञानमयकोशः अपि कथञ्चित् आत्मा भवितुं नार्हति यतः सुषुप्तौ अस्य स्थितिः न सम्भवति एवम् आनन्दमयकोशः अपि आत्मा भवितुं नार्हति कुतः ब्रह्मस्वरूपातिरिक्तः यः एव आनन्दः अस्ति तत्र तारतम्यम् अस्ति स च कदाचित् कः भवति नाम कदाचित् सः आनन्दः लभ्यते कदाचित् सः आनन्दः नैव लभ्यते आनन्दमयकोशे यः आनन्दः याः वृत्तयः उच्यन्ते ताः चिरन्तनाः न सन्ति सर्वदा तासां वृत्तीनां ग्रहणं न भवति अतः आनन्दस्य सततं ग्रहणं न भवति अतः आनन्दमयकोशः अपि आत्मा भवितुं नार्हति किञ्च अज्ञानस्य याः वृत्तयः ताः सर्वाः एव जडाः भवन्ति अतः जडेभ्यः एताभ्यः वृत्तिभ्यः जडाच्च अज्ञानात् आत्मा भिन्नः एव भवति अतः कथञ्चिदपि आनन्दमयकोशः अपि आत्मा भवितुं नार्हति तर्हि आत्मा कः आत्मा एतेभ्यः पञ्चकोशेभ्यः अतिरिक्तः भवति यथा मुञ्जात् इशिकायाः ग्रहणं भवति तत्र मुञ्जं भवति तस्य अन्तः बहु सूक्ष्मा तन्तुरूपा ईशिका तिष्ठति तत्र किं भवति हस्तेन ईशिकायाः मुञ्जात् ग्रहणं भवति एवमेव एतेभ्यः पञ्चकोशेभ्यः आत्मनः ग्रहणं कर्तव्यं यतः पञ्चकोशातिरिक्तः आत्मा पञ्चकोशविवेकेन एव पञ्चकोशेभ्यः विविक्तस्य आत्मनः बोधः सम्भवति अयं च आत्मा शुद्धः भवति यतः अयम् उपाधिना संयुक्तः न भवति यतः उपाधयः कल्पिताः अतः कल्पित उपाधिभिः आत्मनः सविशेषत्वं सोपाधिकत्वं प्रतिपादयितुं न शक्यते मुख्यतया आत्मा निरुपाधिकः एव अस्ति किञ्च आत्मा निर्विकारः अस्ति तर्हि पञ्चकोशाः ततः पञ्चकोशेभ्यः विवेकेन अत्यन्त सूक्ष्मादपि सूक्ष्मतमः भवति यः आत्मा तस्य बोधः अन्ते जायते तर्हि अत्र एषा सरणि बहु रुचिकरा वर्तते कुतः यतः आदौ स्थूलस्य विषयस्य बोधः सम्पाद्यते ततः ततोपि सूक्ष्मः ततः ततोपि सूक्ष्मः ततः ततोपि सूक्ष्मः एवं सूक्ष्मात् सूक्ष्मतरं विषयं ज्ञाप्य अन्ते शाखारुन्धति न्यायेन आत्मनः एव बोधः सम्पाद्यते अस्मिन् शास्त्रे अतः एवं अध्यारोपापवाद न्यायेन अथवा शाखारुन्धति न्यायेन वा अत्र प्रतिपादनं एवं अस्माभिः अस्मिन् वर्गे पञ्चकोशानाम् आलोचनं कृतं किञ्च पञ्चकोशेभ्यः विविक्तः भवति आत्मा इति सः विवेकः प्रतिपादितः आत्मनः स्वरूपं च प्रतिपादितं
आत्मानात्मविवेकश्च प्रतिपादितः इत्युक्त्वा इदानीं सर्वेभ्यः धन्यवादं सूचयित्वा अत्रैव मम भाषणं मम प्रतिपादनं विरम्यते। अहं धन्यवादान् ज्ञापयामि NIOS सङ्घे विद्यमानेभ्यः सर्वेभ्यः आधिकारिकेभ्यः, ते मम कृते एतम् अवसरं कल्पितवन्तः इति। नमः सर्वेभ्यः। थैंक यू सर।